ईश्वरः परमकृष्ण सच्चिदानंद विग्रह अनादिर आदिर गोविंद सर्वकारण कारणम चिंतामणि प्रकर सद्म सुकल्प वृक्ष लक्षावृते सुसुरभीरभिपालयन्तम् लक्ष्मी सहस्रशत संभ्रम सेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि रेणुकणन्तमरविन्दलायताक्षं बर्हावतं समसिताम्बुदसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नागदं प्रणये किलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सद्गुजलद्विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतम् अनादिम् अनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभम् आत्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि पन्थास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिवानां सोऽप्यस्य यत्प्रदसिन्य विचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसो रचयितुं जगद्दण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय दन्तः अण्डान्तरस्थर परमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषाः सुप्तेर्वमेव निगमप्रथिते स्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसप्रतिभाविताभिः ताभिर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्वखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनचुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यमश्यामसुन्दरं चिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारमकरोद भुवनेषु किन्तु कृष्णः स्वयं समभवत् परं पुमानयो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभाभवतो वगतदण्डकोटि कोटिष्वशेषवसुधातिविभूतिभिन्नं तद्ब्रह्मनिष्कलम् अनन्तमनशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि माया यस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदवितायनमाना सत्त्वावलम्बि परसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसतया मनःसु यः गणिनां प्रतिकफलं स्मरताप्युतेत्य लीलायितेन भुवनानि जयत्य सहस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेश हरिधामसु तेषु
ते ते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि। सृष्टिस्थिति प्रलयसाधन शक्तिरेका छायेव यस्य भुवनानि बिभर्ति दुर्धा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि। क्षीरं यथा दधीविकारविषययोगात् सञ्जायते न हि ततः पृथक् हेतोः यः शम्भुतामपि तथा समुपेति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि। दीपाचिरेव हि दशान्तरमभ्युपेत्य दीपायते निवृत्तहेतुसमानधर्मा यस्यात्मगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि। यः कारणानवजले भजति स्म योग निद्रामनन्तजगदण्डसरोपरूपः आधारशक्तिमवलम्ब्य परां स्वमूर्ति गोविन्दमादिपुरुषं तमहं भजामि। यस्येकनिश्चसितकालमथावलम्ब्य जीवन्ति विष्णुर्महानस इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि। आस्वान यथाश्मश्मलेषु निजेषु तेजः स्वीयं यत् प्रकटयत्यति तद्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि। यत्पादपल्लवयुगं विनिधाय कुम्भ वन्दे प्रणामसमये स गणाधिराज विज्ञानविहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि। अग्निर्मही गगनमङ्गुमरित्यशश्व कालस्तथात्मनसिति जगत्त्रयाणि यस्माद् भवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि। यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजाः यस्याज्ञया भ्रमति स्वकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि। धर्मोत्थपापनिचयः श्रुतियस्तपांसि ब्रह्मादिकीटपदगावधयश्च जीवा यद्यत्ममात्र प्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि। यश्चित्रगोपमथवेन्द्रमहोत्सकर्म बन्धानुरूपफलभाजनमातनोति कर्माणि निर्हति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि। यमक्रोधकामसहजप्रणयादिभीति वात्सल्यमोहगुरुगौरवसेवैभावे सच्चिन्त्य सदृशीतनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि। श्रियः कान्तः परमपुरुषः कल्पतरवो द्रुमाभुविश्चिन्तामणि गणमयि तोयममृतं कथागानं नाट्यं गमनमपि वंशि प्रियसखी विदानन्दं ज्योति परमपि तथा स्वध्यामपि च क्षीराब्धि स्रवति सुरभिश्च सुमहान् निमेषार्ध्यख्यो वाव्रजति नहि यात्रापि समयः भजे श्वेतदीपं तमहमेह गोलोकमिति यं विदन्तिस्ते सन्तः क्षितिविरलचारा। हरे कृष्णा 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 हरे हरे, हरे राम राम राम